ॐ आराधितो मनुष्यैस्त्वं शुद्धैर्देवासुरादिभिः आराध्या भक्त्या त्वां मां गृहाण महेश्वर आत्वा वहन्तु हरयः सशतश्वेतैरश्वैः सह केतुमद्भिः वाताजिरैर्बलवद्भिर्मनोजवैराया हि शीघ्रं मम हव्याय शिर्वो ॐ ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो ईशानमावाहयामि मण्डलान्तर्गतं हिरण्मयं भ्राजमान उपशं सुशिस्मितं चण्डाधीतितमकण्डविग्रहं चिन्तयेन्मुनिसहस्रसेवितं शङ्करस्य चरिताकथामृतं चन्द्रशेखरगुणानुकीर्तनं नीलकण्ठ तव पादसेवनं सम्भवन्तु मम जन्म जन्मनि स्वामिन् सर्वजगन्नाथ यावत्पूजामसानकं तावत्तं प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिं कुरु। कलशस्य मुखे विष्णुकण्ठे रुद्रः समासितः मूले तत्तस्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ तु सागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽयजुर्वेदः सामवेदो ह्यदर्वणः अङ्गैशसहिताः सर्वे कलशाम्बुसमाश्रिताः ॐ आकलशे एषु धावति पवित्रे परिशिच्यते उक्तैर्यज्ञेषु वर्धते ॐ आपो वा इदगुं सर्वं विश्वाभूतान्यापप्राणा वा आपप्पसव आपोर्णमापो व्रतमापः सम्राडापो विराडापस्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो युजुगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्सुवराप ॐ गंगे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरि जलेऽस्मिन् सन्निधिं कुरु कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथीति विख्याता पञ्चगङ्गा प्रकीर्तिताः आयान्तु देवपूजार्थं सकलदुरितक्षयकारकाः ॐ कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवमात्मानं च सम्प्रोक्ष्य ॐ त्र्यम्बकैजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु रत्नसिंहासनं समर्पयामि वागर्धाविव संवृक्तौ वागर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वन्दे शम्भुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् आवाहितो भव स्थापितो भव सम्मुखो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव प्रसीद प्रसीद ॐ सद्यो जातं प्रबध्यामि आवाहनं समर्पयामि सद्यो जाताय वै नमो नमः आसनं समर्पयामि भवे भवेन पाद्यं समर्पयामि अधिभवे भवस्व माम् अर्घ्यं समर्पयामि भवोद्भवाय नमः आचमनीयं समर्पयामि वामदेवाय नमः स्नानम् आपो यष्ठामयो भुवस्थानभूर्जे ददातनां महेरणाय चक्षसे यो वस्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वदाम् आपो जनयदाचनः ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गधे सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः आप्यायस्वमधिन्तमसोमविश्वाभिरूतिभिः भवानः सप्रदस्तमः सन्तेपयागुंसि मयुयन्तुं सन्तेपयागुंसि समुयन्तु वाजा संवृष्णियान्यभिमातिशाहः आप्यायमानो अमृताय सोमदिविस्रवागुस्युत्तमानि दिश्वा दधिक्रावुन्नो अकारिसञ्जिष्णो रस्वस्य वाजिनः सुरभिनो मुखाकृत्प्रण आयोगुं शितारिषतु वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितोत्मुना त्वच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः
घृतं मिमिक्षते घृतमस्य योनिर्घृते श्रितो घृतमवस्य दामाम् अनुस्वदमावहमादयस्व स्वाहा कृतं प्रवक्षि हव्यम् अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्धरूपेभ्यः। ॐ हिरण्यवर्णासुचयपावकायासु जातः कश्यपोयास्विन्द्रः अग्नीया गर्भं दधिरे विरूपास्तान आपस्य गुस्यो न भवन्तु यासागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानां मधुश्चतस्सुषयो याः पावकास्तान आपस्य गुस्यो न भवन्तु यासान् देवादिविकृण्वन्ति वक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्धन्ति शुक्रास्तान आपस्य गुस्यो न भवन्तु शिवे नमा चक्षुषा पश्यतापस्य वया तनुवोपस्पृशतत्वचं मे सर्वागुम् अग्निगुं रप्सुसदोहुवे वो मयि वच्चो बलमोजो निदत्ता मधुवातारुतायते मधुक्षरन्त्य सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतो शशि मधुमत्पाद्दिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः यन्मधुनो मदभ्यं परमन्नाद्यं वीर्यं तेनाहं मधुनो मदभ्येन परमेनान्नाद्येन वीर्येण परमोऽन्नाधो मदव्योसानि तत्पुरुषा विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। स्वाधुपवस्वदिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदा आभ्यः ताः शर्करा अभवन्तः शर्करा नागुं शर्करत्वं वज्रो वै शर्कराः पशुरग्निर्यच्चक्राभिरग्निं परिविनोति वज्रेणैवास्मै पशून् परिगृह्णाति तस्माद्वज्रेण पशवः परिगृहीतास्तस्मास्तेयानस्तेयसो नोपहरते त्रिसप्ताभिः पशुकामस्य परिविनुयातु तानस्य वा शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भूतममृतं प्रजासु तस्संवरन्नुत्तरतो निदायाम् अतिप्रयच्छन्दुरितिन्तरेयम्। ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। याः परिनीर्या अपला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुम् असः गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीः ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियम्। ॐ अतिथिर्देवा गन्धर्वा मनुष्या पितरोऽसुरास्तेषागुं सर्वभूतानां माता मेदिनी महती मही सावित्री गायत्री जगद्गुर्वी पृथ्वी बहुला विश्वा भूता कतमा कायासां सत्येति मृतेति वसिष्ठः। ॐ आपो इष्ठामयो भुवस्तानवोर्जे ददातनां महेरनाय चक्षसे यो वस्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वदाम् आपो जनयदाचनः।